नमस्कार हाँ नमस्कार। नमस्कार नमस्कार। आरभामः आरंभ जन्माद्यस्य यतो नयादितरतश्चार्थे तेजो वारिमुदाम यथा विनिमयो यत्र त्रिसर्गो मृषा धामना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि यं प्रभुरजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् श्रीगुरुभ्यो नमः। अस्तु व्यास उवाच इति श्लोकद्वयं श्लोक तृतीयश्लोकः अद्य द्रष्टव्यः सप्तमः श्लोकः पञ्चमे अध्याये त्वं पर्यटन् नर्क इव त्रिलोकीम् अन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्वा। वेदव्यासः नारदं प्रति वदति त्वं मदीयं न्यूनं विचक्ष्व विचार्य वद मयि कापि न्यूनता दृश्यते किमपि मदीयं कर्तव्यं इतोपि न कृतम् अलं बुद्धिः मम नास्ति तृप्तिः नास्ति तादृशन्यूनता कुत्र अस्ति किं मया कर्तव्यम् अवशिष्टं तत् अलं विचक्ष्व सम्यग् वद। कुत इति चेत् त्वं पर्यटन् अर्क इव त्रिलोकी अर्कः सूर्यः सूर्यः किमर्थम् अर्कः इत्युच्यते अर्च्यत्वात् अर्कः अर्च्यः नाम पूज्यः इत्यर्थः अर्चपूजायामिति धातु। सूर्यः यदा सन्ध्यां भवति तदा सर्वैः गायत्र्यादिभिः मन्त्रैः अर्च्यः भवति प्रातःसन्ध्यायां सायं सन्ध्यायां च सूर्यः अर्च्यः अर्घ्यप्रदानादिना तस्य पूजां कुर्वन्ति गायत्रीमन्त्रैः अतः अर्च्यत्वादर्कः तथा च अर्को नाम सन्ध्याकालीनः सूर्यः। अनन्तरं मध्याह्ने सूर्यः यदा शिरसि भवति तदा अत्यन्तं घर्मतापं तिग्मांशुः भवति इति मध्याह्ने सूर्यः तिग्मांशुः इति कथ्यते अथवा रविः इति शब्देन कथ्यते प्रातःकाले सायङ्काले च सः अर्कशब्देन कथ्यते। सः अर्कः पर्यटन् सर्वत्र सञ्चरति उदयं प्राप्य सर्वत्र सञ्चरति अस्तङ्गतः पुनः सर्वत्र सञ्चरति नाम अन्यस्मिन् देशे अन्येषु देशु सञ्चरति। एवम् अर्कः इव त्रिलोकीं त्वं पर्यटन् अपि च अन्तश्चरो वायुरिव आत्मसाक्षी। ज्ञानं द्विविधं बाह्यं ज्ञानम् आन्तरं ज्ञानं चेति बाह्यज्ञानं सञ्चारादिना भवति लोकसञ्चारादिः बाह्यज्ञानाय कारणं भवति अन्तः ज्ञानं तावत् ध्यानादिना भवति श्रुतं दृष्टञ्च विषयं दीर्घकालं यावत् मनसि स्थापयामश्चेत् तद्विषये चिन्तनं जिज्ञासा च भवति चेत् तदा आन्तरं ज्ञानं जायते इति तथा च आन्तरज्ञानाय आन्तरिक त्वन्तु सर्वेषां बाह्यमपि अस्ति सर्वेषाम् अन्तः अपि असि अतः अन्तर्ज्ञानी अपि असि अन्तश्चरः अन्तश्चरः नाम त्रिलोक्याः अन्तश्चरः इति न सर्वेषां मनसि अपि चरसि इति अर्थः नारदः। यतः नारदः अस्माकं मनसः अपि नियामकः अस्ति सः न केवलं बाह्यदेवता अन्तर्देवः अपि भवति सः यथा चन्द्रः चन्द्रः चन्द्रमनसो जातः इति पुरुषसूक्तानुसारेण
भगवतः मनसा चंद्रस्य जननं भवति अतः चंद्रः मनोजः इति व्यवह्रियते सः चंद्रः भगवतः मनसः सकाशात् जातवान् सः सर्वेषां मनसः नियामकः भवति मनोभिमानी भवति चंद्रः मनसः अनेके अभिमानिनः सन्ति चंद्रः एवं कामः नाम मन्मथः तथा इन्द्रः एवमेव रुद्रः तथा सकल मनोभिमानिनी भवति लक्ष्मीः एवं एते देवाः मनोभिमानिनः तत्र चंद्रोपि मनसः अभिमानी सः मनसः सकाशात् जातः एवमेव नारदः अपि बुद्धेः अभिमानी भवति यतः सः बुद्धेः अभिमानी नारदः अतः सः अन्तश्चरः सर्वेषां शरीरान्तः चरति इति अन्तश्चरः वायुरिव इदानीं वायुः बहिरपि चरति अन्तः अपि चरति सूर्यः केवलं बहिः चरति न तु अन्तः चरति परन्तु वायुः बहिः यः सञ्चरति स एव नासिकाद्वारा शरीरं प्रविशति यदा सः वायुः अन्तः परिचरति तदा तस्य प्राणः इति नाम प्राणापानव्यानोदानसमानभेदेन सः वायुः प्रदेशभेदात् भिन्ननामवान् भवति हृदि प्राणः गुदे अपानः समानो नाभिसंस्थितः उदानः कण्ठदेशस्थः व्यानः सर्वशरीरकः इति एक एव प्राणः यदा हृदये भवति तदा सः प्राणः इत्युच्यते यदा अस्माभिः तस्य आहारस्य बहिर्निस्सारणं करोति तदा सः अपानः इत्युच्यते यदा सः एव वायुः अस्माभिः भुक्तस्य आहारस्य रसं शरीरस्य सर्वे सर्वासु नाडीषु यत्र विशिष्यशक्तिः अपेक्षिता तत्र अधिकं यत्र न्यूना शक्तिरपेक्षिता तत्र न्यूना इति रीत्या समम् आसमन्तात् नयति इति समानो भवति सः नाभिसंस्थितः सन् क्वचित् उदानः कण्ठं देशं गत्वा शब्दानाम् उच्चारणं कारयति उपरि गत्वा अतः सः कण्ठदेशस्थः भवति सः उदानः उत् आ नयति शब्दम् इति उदानः इत्युच्यते एवं व्यानः इति विविधतया आनयति इति व्यानः नाम सर्वनाडीषु संस्थितः सर्वदेश सर्वदेहेषु संस्थितः सन् अस्माकं प्रज्ञानयनाय नर्व् यद्भवति अस्माकं प्रज्ञानयनाय प्रज्ञातन्तवः तेषु यः प्रविशति सः व्यानः इत्युच्यते इति तेषां कर्मभेदात् एवं तेषां स्थानभेदाच्च एकस्यैव प्राणस्य वायोः अन्यानि नामानि भवन्ति इत्थञ्च शरीरे सञ्चारशीलः एकः एव वायुः बहिः अपि चरति यदा बहिः चरति तदा वायुः यदा अन्तश्चरति तदा प्राणः एतावानेव भेदः अथापि एक एव खलु सः तदुच्यते अन्तश्चरो वायुरिव वायुः यथा बाह्यं चरः अन्तश्चरश्च भवति तद्वत् अयं नारदः त्रिलोकीम् अन्तश्चरः त्रिलोकीं बहिश्चरः सर्वत्र सञ्चरति एषः आत्मसाक्षी इदानीं बहिः यः चरति सः बाह्यज्ञानं विशिष्य प्राप्नोति अन्तः यः चरति सः सर्वेषाम् आत्मसाक्षी भवति आत्मसाक्षी नाम किम् अस्माभिः यद्यदनुभूयते तत्सर्वम् अन्यान् प्रति वयं न वदामः यथा अस्माभिः स्वप्नेषु दृश्यते अनेके विषयाः दृश्यन्ते स्वप्नदृष्टं सर्वम् अर्थं सर्वोऽपि सर्वस्मै कथयति वा न कथयति स्वस्य अन्तः आलोचनं करोति एवं सः मनोरथान् चिन्तयति तान् सर्वान् अन्यान् प्रति न वदति सर्वं सर्वं प्रति न वदति परन्तु यदा एतस्य ज्ञानम् अन्यस्मै न प्रदर्शितं तदा तस्य तादृशं ज्ञानमस्ति इत्यत्र कः साक्षी इति चेत् आत्मसाक्षी स्वयमेव साक्षी भवति मम एतादृशं ज्ञानं जातम् इत्यत्र किं प्रमाणम् इत्युक्ते अहमेव साक्षी इति न केवलं मम विषये मम ज्ञान मम बुद्धिविषये अहमेव साक्षी नारदोऽपि साक्षी यतः नारदोऽपि बुद्ध्यभिमानी सन् अन्तश्चरति सर्वेषाम् अन्तश्चरति अतः तस्य तस्य ज्ञानस्य सः सः अन्तःसाक्षी आत्मसाक्षी भवति परन्तु नारदः सर्वेषां शरीरिणाम् आत्मसाक्षी भवति इति विशेषः त्वं परियटन्नर्क इव त्रिलोकीम् अन्तश्चरो वायुरिव आत्मसाक्षी आत्मसाक्षी त्वमसि अपि च त्वं भारतधर्मेषु स्नातः असि
भागवत धर्मेषु स्नातः असीत् अत्र स्नातः असीत्यस्य कोऽर्थः वस्तुतः स्नातः नाम स्नाशौच इति धातुः स्नानं कृतं तया इति ज्ञानं भवति परन्तु ज्ञाने विद्यायां सः स्नातः इति इत्यस्य कोऽर्थः सः विद्या विद्यायां स्नातः नाम विद्यायां निष्णातः इत्यर्थः स्नातः नाम निष्णातः तद्विषये चतुरः सर्वं पारङ्गतं तेन इत्यभिप्रायेण स्नातः इति उच्यते तस्य निस् इति उपसर्गः भवति चेत् निस् स्नातः निष्णातः इति भवति अपि च स्नातकाः इति भवन्ति इदानीं स्नातकोत्तर अध्ययनम् इत्यादि शब्दाः लोके भवन्ति तत्र स्नातकः इत्यस्य अर्थः स्नातः इति स्नानं कृतवान् इति गुरुकुलेषु किं क्रियते गुरवः शिष्यान् अक्षराभ्यासं कारयित्वा तेषां पाठयन्ति ते तु पठन्ति बहुशः द्वादशवर्षपर्यन्तं गुरुकुले अध्ययनं भवति द्वादशवर्षसमाप्तेः परं तेषाम् अध्ययनं समाप्यते खलु तदा गुरुः समावर्तनम् इति एकं संस्कारं कारयति विद्यायाः आरम्भे उपनयनम् इति संस्कारं कारयति विद्यायाः समाप्तिकाले समावर्तनम् इति एकः संस्कारः समावर्तनम् इत्यस्य अर्थः कः प्रतिनिवर्तनम् इति सम् आवर्तनम् इत्युक्ते प्रतिनिवर्तनं नाम गुरुकुलं यः गतवान् सः पुनः स्वगृहं प्रति निवर्तते तदेव समावर्तनम् इति तस्य नाम तत्र समावर्तनकाले गुरुः एकं कलशं संस्थाप्य तस्मिन् कलशे गङ्गादिशुद्धोदकं संस्थाप्य कलशस्य अभ्यर्थनं कृत्वा तेन कलशेन एतस्य शिष्याय अभिषेकं करोति यदा शिष्याय कलशस्नानं भवति तदा शिष्यः स्नातः कलशस्नानेन स्नातः भवति स्नात एव स्नातकः अयं स्नातकः इत्युक्ते गुरुकुलविद्याभ्यासस्य अवभृतस्नानं जातम् इत्यर्थः यथा यज्ञस्य समाप्तिकाले अवभृतस्नानम् इति भवति खलु तद्वत् गुरुकुलविद्याभ्यासरूपसङ्कल्पव्रतं यद्वर्तते ब्रह्मचर्यव्रतं तस्य व्रतस्य समाप्तिकाले तादृशयज्ञस्य ज्ञानयज्ञस्य समाप्तिकाले एकम् अवभृतस्नानं भवति तत्तु गुरुः करोति गुरुणा क्रियते तादृशस्नानं यदा एतस्य समाप्तं तदा एषः स्नातकः इत्युच्यते तथा च लक्षणया स्नातकशब्दः किं वक्ति अधीत सर्वविद्यः नाम सर्वविद्याम् अधीतवान् इत्यर्थः एवं सः महाभारते स्नातकः इत्यस्य अर्थः महाभारतं सम्पूर्णतया अधीतवान् सः वेदेषु स्नातकः नाम वेदं सम्पूर्णतया अधीतवान् एवं भागवतधर्मेषु स्नातकः इत्युक्ते भागवतधर्मं सम्पूर्णतया जानाति इत्यर्थः परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य परावरे ब्रह्मणि परमात्मा परावरब्रह्म इत्युच्यते कोऽर्थः परमात्मनः परावरब्रह्म इति कथं नाम इति चेत् परावरं नाम परं नाम श्रेष्ठम् अवरं नाम कनिष्ठम् वरः न भवति इत्यवरः परावरः परोऽपि अवरोऽपि इति अर्थः न पराः अपि अवराः यस्य सः परावरः पराः नाम श्रेष्ठाः श्रेष्ठाः के रुद्रब्रह्मादयः श्रेष्ठाः ते रुद्रब्रह्मादयः श्रेष्ठाः अपि अवराः यस्मात् परमात्मनः सकाशात् तेऽपि अवराः अतः ते सः परमात्मा परावरः इत्युच्यते तथा च परावरः इत्युक्ते सः अयं श्रेष्ठोऽपि वर्तते कनिष्ठोऽपि वर्तते इति नार्थः ये कनिष्ठाः ये श्रेष्ठाः ते अपि यस्मात् कनिष्ठाः सः परावरः परात्परः इत्यर्थः परावरो नाम परात्परः परेभ्योऽपि परः इत्यर्थः अनुत्तमादिशब्दवत् अनुत्तमो दुरादर्शः इति विष्णुसहस्रनामसु भगवतः एकं नाम भवति अनुत्तमः इति अनुत्तमशब्दस्य अर्थः कः अयं न उत्तमः अनुत्तमः एवं नार्थः यदि न उत्तमः अनुत्तमः इत्यर्थः क्रियते तर्हि परमात्मनः अनुत्तमत्वम् इत्यस्य अर्थः सः अवरः इति स्यात् तथा च अनुत्तम इति शब्दस्य तत्र अर्थः कः वक्तव्यः न विद्यते उत्तमः यस्मात् सः अनुत्तमः इति खलु अर्थः वक्तव्यः अर्थात् अत्र तत्पुरुषसमासः नञ् तत्पुरुषसमासः न स्वीकर्तव्यः बहुव्रीहि समासः स्वीकर्तव्यः न विद्यते उत्तमः यस्मात् परमात्मनः सकाशात् उत्तमः कोऽपि न विद्यते अतः परमात्मा अनुत्तमः इत्युच्यते
विष्णुसहस्रनामसु अनुत्तमो दुरादर्शः इति अनुत्तमशब्दः विष्णुसहस्रनामसु दृश्यते। एवं पुराणेषु अनेकेषु स्थलेषु अनुत्तमं स्तोत्रं योऽनुत्तममिदं स्तोत्रम् इत्यादि प्रयोगाः दृश्यन्ते। अनुत्तमम् इदं स्तोत्रम् इति अनुत्तमं स्तोत्रं नाम एतस्मात् स्तोत्रात् उत्तमम् अन्यत् स्तोत्रं नास्ति इत्यर्थे अनुत्तमशब्दः तत्र प्रयुज्यते। तद्वदत्र परावरः इति शब्दः बहुव्रीहि समासः स्वीकर्तव्यः। पराः नाम श्रेष्ठाः, पराः अपि अवराः नाम न्यूनाः, यस्मात् सकाशात् सः परमात्मा परावरः इत्युच्यते। परावरे ब्रह्मणि यतः अयं ब्रह्म, ब्रह्म नाम किं? बृहत्वात् ब्रह्म इत्याह। उपनिषत्सु प्रश्नः अथ कस्मादुच्यते ब्रह्मेति, ब्रह्म इति शब्दः किमर्थं भगवति प्रवर्तते इति। उत्तरमस्ति अथ कस्मादुच्यते ब्रह्मेति, बृहन्तो ह्यस्मिन् गुणाः, यतः अस्मिन् बृहन्तः गुणाः सन्ति, यतः अयं गुणैः बृहत् वर्तते, तस्मात् इदं ब्रह्म, इदं परमात्मतत्त्वं ब्रह्म इत्युच्यते इति। तथा च परावरत्वादेव अयं ब्रह्म भवति, तस्मिन् ब्रह्मणि धर्मतः व्रतैः स्नातस्य, त्वं तस्मिन् ब्रह्मणि स्नातः वर्तसे नाम ब्रह्मविषये बहु विज्ञानी वर्तते, बहु ज्ञानं तव अस्ति। एवं व्रतैः स्नातस्य, व्रतैः तत्र ब्रह्मणि विषये ये व्रताः वर्तन्ते, यानि व्रतानि वर्तन्ते तादृशेषु वेदोक्तधर्मानुष्ठानेन स्वाध्यायनियमैश्च त्वं स्नातः वर्तसे। अत्र ब्रह्मशब्दस्य अर्थद्वयं पूर्वं मया निरूपितं। ब्रह्मशब्दः परमात्मनि अपि वर्तते, परमात्मवाचकवेदेषु अपि वर्तते। ब्रह्मोपदेशः इत्यस्य अर्थः वेदोपदेशः इति। ब्रह्मशब्दः वेदवाच्य, किमर्थं वेदं ब्रह्मशब्दः वक्ति इत्युक्ते वेदानामिपि बृहत्वात् वेदाः ब्रह्मशब्देन कथ्यन्ते। बृहत् यद्वर्तते तद्ब्रह्म, भगवतः बृहत्वात् भगवान् ब्रह्म भवति। बृहद्भूतं ब्रह्म तदेव वक्तुं शक्नोति यः विशिष्य बृहत् भवेत्। तादृशशब्दराशिः वेदः इति कृत्वा वेदः अपि ब्रह्मशब्देन, एकं शब्दब्रह्म अपरं परं ब्रह्म इति शब्दब्रह्म परब्रह्मवेदेन ब्रह्म द्विविध। शब्दब्रह्म इत्युक्ते वेदः, वेदः अपि परावरब्रह्म भवति। परावरब्रह्म कुतः? पराः नाम किं पुराणादयः, अपि अवराः न्यूनाः, यस्मात् तादृशं ब्रह्मवेदः। अर्थात् वेदस्य सकाशात् सर्वोपि शब्दराशिः न्यूनः वर्तते इति कृत्वा वेदः परावरं ब्रह्म। तादृशे ब्रह्मणि धर्मतो व्रतैः स्नातः, वेदेषु धर्मतः व्रतैः स्नातः। व्रताः के? वेदाध्ययनार्थं व्रतचतुष्टयम् अपेक्षितम्। उपनयनव्रतानन्तरं व्रतचतुष्टयं, महानाम्नि महाव्रतम्, उपनिषद्व्रतं, गोदानव्रतम् इति व्रतचतुष्टयम् इति एतस्य नाम। एतादृशव्रतचतुष्टयम् अनुष्ठीयते चेदेव वेदाध्ययनं सम्पूर्णं भवति इति। तादृशव्रतं धर्मतः भवितुमर्हति। धर्मतः इत्युक्ते तत्र प्रतिव्रतम् एकैकः संस्कारः, तस्य संस्कारस्य सन्निधौ गोदानम्, एवं गुरुशुश्रूषा, एवं गुरूणां वचनं यद्वर्तते तद्वेदवाक्यमिव शिरसा धारणम् इत्यादि कर्तव्यम्। एतादृशं यत्सर्वं कृतं तर्हि अयं धर्मतः व्रतं समाप्तवान्, धर्मतः व्रतैः अयं स्नातः इति व्यवह्रियते। तथा च परावरे ब्रह्मणि परमात्मनि, परावरे ब्रह्मणि वेदे, धर्मतः व्रतैः, धर्मविहिताः ये यानि धर्मविहितानि यानि व्रतानि वर्तन्ते, महानाम्नि प्रभृतीनि व्रतानि, तैः व्रतैः स्नातस्य नाम सम्पूर्णतया अध्ययनं समापितस्य, अध्ययनसमाप्त अध्ययनवतः मे अध्ययनवतः स्नातस्य नूनमलं विचक्ष्व। अत्र त्वं सर्वं जानासि, अतः मया किमपि कर्तव्यं खलु, किं न्यूनमस्ति मयि इति अहं न जानामि। वस्तुतः ज्ञातुम् अहमपि पारयामि कुत इति चेत्, अहमपि परावरे ब्रह्मणि धर्मतो व्रतैः स्नातोऽस्मि, अहमपि ब्रह्म जानामि, वेदं जानामि, सर्वं जानामि, अथापि मां प्रति त्वं यत् न्यूनमस्ति तत् अलं सम्यक् विचक्ष्व, विचार्य वद। इत्थञ्च अत्र किं पृच्छति एषः? त्वं लोकसञ्चारी, अपि च सर्वेषाम् अन्तश्चरसि,
सर्वसाक्षी वर्ते वर्तसे अहम तावत् परम ब्रह्म जानामि एवं अवरम ब्रह्म वेद वैराख्यम ब्रह्म जानामि परावरम ब्रह्म जानामि तत्र धर्मतः व्रतैहि अहम स्नातोऽस्मि अथापि मम किञ्चित् न्यूनता का जाता इतोपि कर्तव्यं किमपि अवशिष्टमिति अतृप्तिरस्ति तत् किं न्यूनमिति अहं न ज्ञातुं पारये त्वम् अलं विचक्ष्व सम्यक् तत् विचार्य वद किं मया कर्तव्यं येन कृतेन मया तृप्तिः प्राप्यते ओ इदानीं सम्यक् कृतम् इति ज्ञानं जायते तादृशं किमिति विचार्य वद विचक्ष्व इति धातु तत्र चष्टे चक्षाते चक्षते इति चक्षिं व्यक्तायां वाचि इति धातोः लटि रूपं वर्तते तस्य लोटि लकारे किं भवति चष्टां चक्षातां चक्षतां चक्ष्व चक्षातां चक्ष्वं चक्षै चक्षावहि चक्षामहि इति धातुः भवति तत्र मध्यमपुरुषे एकवचने चक्ष्व इति भवति वि इति उपसर्गे सति विचक्ष्व इति भवति विचक्ष्व नाम विचार्य वद इत्यर्थः नारद उवाच एवं यदा व्यासः अवादीत् तदा नारदः वदति भवतानुदित प्रायं यशो भगवतो मलं येनैवासं न तुष्येत मन्ये तद्दर्शनमखिलम् नारदः वदति अयि वेदव्यास भवता तावत् सर्वम् उक्तमस्ति महाभारते अविद्यमानं किमस्ति सर्वं तया उक्तम् भगवद्विषये यद्वक्तव्यं तत् अवक्तव्यमिति नावशेषितम् भवता अनुदितप्रायं यशो भगवतो मलं तत् सर्वम् उक्तवान् अथापि सः नारदः वदति अयि वेदव्यास त्वया महाभारतं विरचितं पुराणानि विरचितानि तेषु किमुक्तं तेषु सर्वेषु महाभारते धर्म पाण्डवानां कौरवाणां कथा पाण्डवानां कौरवाणां वंशानुचरितम् इदम् उक्तं परन्तु भगवतः माहात्म्यं केवलं वर्णितमिति कुत्र अस्ति वल महाभारते केवलं भगवतः माहात्म्यं किं वर्णितं भगवतः कृष्णस्य कथा एव वर्णिता वा न तत्र पाण्डवानां कौरवाणां कथा वर्णिता एवं समग्रे वेदे वेदः तावत् त्वया विभक्तः तत्र ऋग्वेदे भगवतः प्रशंसाविषयः यजुर्वेदे यज्ञयागादीनां निरूपणं सामवेदे तु सङ्गीतद्वारा भगवतः स्तुतिः अथर्ववेदे तु लोके विषयाणां प्रतिपादनम् एवमस्ति तथा च भगवान् एव अत्र कथ्यते इति किमपि त्वया विरचितः ग्रन्थः कोऽपि अस्ति केवलं भगवत्तत्त्वप्रतिपादकमिति एकः एकं किमपि अस्ति वा नास्ति अतः तादृशं किञ्चित् त्वया कर्तव्यम् इति नारदः त्वया किमपि इतोपि न कर्तव्यं तृप्तिः नास्ति इत्यस्ति खलु इदमेव तादृशं लोके जनानाम् अपेक्षितं तत्कुरु इति नारदः वदति इदानीम् अत्र प्रथमश्लोकः अयमस्ति भवता अनुदितप्रायं त्वम् उक्तवान् अतापि अनुदितमिव उक्तं चेदपि नोक्तमिव किं भगवतः यशः भगवतः माहात्म्यं परमात्मनः माहात्म्यं यद्वर्तते तत् अनुदितप्रायम् भगवतः यशः कीदृशम् अमलं परिशुद्धं यशः तत् तत् अनुदितप्रायम् उक्तं चेदपि अनुक्तप्रायं कुत इति चेत् महाभारते यद्यपि भगवतः माहात्म्यम् उक्तं त्वया परन्तु सर्वेपि महाभारतं कथं पठन्ति दुर्योधनस्य एवं युधिष्ठिरस्य च कथा इति पठन्ति तत्र भगवतः अमलं यशः नैव दृश्यते येनैवासौ न तुष्येत येन भगवतः केवलमाहात्म्येन असौ अयं नाम आत्मा इदं मनः भवदीयं मनः तुष्येत सम्पूर्णतया तुष्टिं प्राप्नोति मन्ये तद्दर्शनम् खिलं तादृशम् एकं दर्शनम् खिलं खिलं नाम अवशिष्टम् अखिलं नाम पूर्णं खिलं नाम अवशिष्टम् तया कर्तव्यं किञ्चित् अवशिष्टं किं तत् इत्युक्ते भगवतः केवलं चरितस्य माहात्म्यस्य वर्णनं कर्तव्यं नाम श्रीमद्भागवतं विरचनीयं भागवतस्य रचनाय अत्र नारदः युधिष्ठिर वेदव्यासं प्रेरयति इति विषयः अत्र इतोपि एतस्य वचनमस्ति तत्तु श्वः अस्माभिः पठ्यते कृष्णार्पणमस्ति धन्यवादः धन्यवादः А вы поняли это с паравара? Я что-то не очень понял.
Я понял с анутамой, а вот с параварой что-то я не понял. Кто-то я, может? К сожалению, тут хотела вас спросить тоже. Ладно. Авара это ньюнам. Авара это ньюнам, да? А пара это, в общем. Пара средство, да. Он говорит, пара это средство, авара это ньюнам. Но я не понял, как это с анутамой связано. Анутама мне очень понравилось, как он объяснил. Вы поняли, да, как он объяснил анутама? Ну, что это не найн, а это бахуврихи. Ну, что-то да. Что-то сакшат такого нет, садришан такого. Что нет никого выше. Анутама значит не то, что он не утама. Получается, что имя Господа, что он не утама, что он не лучший. Нет, что нет никого лучшего, чем он. Анутама значит, у него, для него нет никого высшего, чем он. Да, здорово. То есть, если была бы Татпуруша, то это было бы то, что он никого не вешает. Да, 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 да. Классно. То есть, анутама, я тоже всегда думал, что это такое. А это бахубрихи, анутама. Окей, ладно, все. Спасибо. Да тогда вы мне пришлите, я послушаю, может быть, сейчас про эту ссылочку или что-то. Что да, сейчас я перешлю, мне тоже интересно. Поделитесь потом, если... Да-да-да, чтобы мы тоже поняли.